कृष्णपिट्टाय भूतले श्रीमते देवपताका स्वामिने इति नामिने नमो आचार्यपादाय निताय कृपाप्रदायिने गौरकथा दामोदाय नगरगामतारिणे वंशाकल्पतरुभ्यश्च कृपासिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। करपुण्यदोषोपहता सर्वः उष्यामितां धर्म समूढचित्तः दशया छान्दसि तं ब्रूहि तन्मे शिष्यस्य अहं च दिमन्त्वं पपन्यं शिष्यस्य अहं च दिमन्त्वं पपन्यं शिष्यस्य अहं च दिमन्त्वं पपन्यं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं चरा तथा देहान्तरप्राप्ति धीरा तत्र न मुह्यति न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वत अयं पुराणो न हन्यते हन्यमाने शरीरे न हन्यते हन्यमाने शरीरे न हन्यते हन्यमाने शरीरे भोगेश्वरपचतानां त्वया पहुतचेतसां व्यवसायति विकापुतिः संमातो न विधीयते प्रकृतेः क्रियमाणानि गौणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा वत्साहमिति मन्यते